ध्यायामि नरसिंहाख्य ब्रह्मवेदान्तगोचरं भवाब्धितरुणोपायं शङ्खचक्रं धरं पदम्। नीलां रमां च परिभूय कृपारसेन स्तम्भे स्वशक्तिमनघां विनधाय देवीं प्रह्लादरक्षणविदायवती कृपाते श्रीनारसिंह परिपालय मां च भक्तम्। इन्द्रादिदेवनिकरस्य किरीटकोटि प्रत्युक्तरत्नप्रतिबिम्बितपादपद्मा कल्पान्तकालघनगर्जनतुल्यनादा श्रीनारसिंह परिपालय मां च भक्तम्। प्रह्लादईड्यप्रलयार्कसमानवक्त्रा हुङ्कारनिर्जितनिशाचरबृन्दनाथ श्रीनारदादिमुनिसङ्गसुधीयमाना श्रीनारसिंह परिपालय मां च भक्तम्। रात्रिञ्चरादिजठरात्परिसंश्रियमाना रक्तं निपीय परिकल्पितसाश्रिमाला विद्राविताखिलसुरोग्रनृसिंहरूपा श्रीनारसिंह परिपालय मां च भक्तम्। योगीन्द्रयोगपरिरक्षणदेवदेव दीनार्तिहारि विभवागमगीयमाना मां वीक्ष्य दीनमशरण्यमगण्यशीला श्रीनारसिंह परिपालय मां च भक्तम्। प्रह्लादश्लोकनिवारणभद्रसिंह नक्तं चरेन्द्रमदखण्डनवीरसिंह इन्द्रादिदेवजनसन्नुतपादपद्मा श्रीनारसिंह परिपालय मां च भक्तम्। तापत्रयाब्धिपरिशोषणबाडवाग्ने ताराधिपपत्रिनिभावनदानवारे श्रीराजराजवरदाखिललोकनाथ श्रीनारसिंह परिपालय मां च भक्तम्। ज्ञानेन केचिदिवलम्ब्य पदाम्बुजन्ते केचित्सुकर्मनिकरेण परे च भक्त्या मुक्तिं गताः खलु जना कृपया मुरारे श्रीनारसिंह परिपालय मां च भक्तम्। नमस्ते नारसिंहाय नमस्ते मधुवैरिणे नमस्ते पद्मनेत्राय नमस्ते दुःखहारिणे नमस्ते दुःखहारिणे। ध्यायामि नरसिंहाख्य ब्रह्मवेदान्तगोचरं भवाब्धितरुणोपायं शङ्खचक्रं धरं पदम्। नीलां रमां च परिभूय कृपारसेन स्तम्भे स्वशक्तिमनघां विनधाय देवीं प्रह्लादरक्षणविदायवती कृपाते श्रीनारसिंह परिपालय मां च भक्तम्। इन्द्रादिदेवनिकरस्य किरीटकोटि प्रत्युक्तरत्नप्रतिबिम्बितपादपद्मा कल्पान्तकालघनगर्जनतुल्यनादा श्रीनारसिंह परिपालय मां च भक्तम्। प्रह्लादईड्यप्रलयार्कसमानवक्त्रा हुङ्कारनिर्जितनिशाचरबृन्दनाथ श्रीनारदादिमुनिसङ्गसुधीयमाना श्रीनारसिंह परिपालय माञ्च भक्तम्। रात्रिञ्चरादिजठरात्परिसंश्रियमान रक्तं निपीय परिकल्पितसाश्रिमाला। विद्राविताखिलसुरोग्रनृसिंहरूपा श्रीनारसिंह परिपालय माञ्च भक्तम्। योगीन्द्रयोगपरिरक्षण देवदेव दीनार्तिहारि विभवागमगीयमान। मां वीक्ष्य दीनमशरण्यमगण्यशील श्रीनारसिंह परिपालय माञ्च भक्तम्। प्रह्लादश्लोकनिवारण भद्रसिंह नक्तं चरेन्द्रमदखण्डन वीरसिंह। इन्द्रादिदेवजनसन्नुतपादपद्मा श्रीनारसिंह परिपालय माञ्च भक्तम्। तापत्रयाब्धिपरिशोषणबाडवाग्ने ताराधिपपत्रिनिभावनदानवारे। श्रीराजराजवरदाखिललोकनाथ श्रीनारसिंह परिपालय माञ्च भक्तम्। ज्ञानेन केचिदिवलम्ब्य पदाम्बुजन्ते केचित्सुकर्मनिकरेण परे च भक्त्या। मुक्तिं गताः खलु जना कृपया मुरारे श्रीनारसिंह परिपालय मां च भक्तम्। नमस्ते नारसिंहाय नमस्ते मधुवैरिणे नमस्ते पद्मनेत्राय नमस्ते दुःखहारिणे नमस्ते दुःखहारिणे। ध्यायामि नरसिंहाख्य ब्रह्मवेदान्तगोचरं भवाब्धितरुणोपायं शङ्खचक्रं धरं पदम्। नीलां रमां च परिभूय कृपारसेन स्तम्भे स्वशक्तिमनघां विनधाय देवीं। प्रह्लादरक्षणविदायवती कृपाते श्रीनारसिंह परिपालय माञ्च भक्तम्। इन्द्रादिदेवनिकरस्य किरीटकोटि प्रत्युक्तरत्नप्रतिबिम्बितपादपद्मा। कल्पान्तकालघनगर्जनतुल्यनादा श्रीनारसिंह परिपालय माञ्च भक्तम्। प्रह्लादयीड्य प्रलयार्कसमानवक्त्रा हुङ्कारनिर्जितनिशाचरबृन्दनाथ। श्रीनारदादिमुनिसङ्गसुधीयमान श्रीनारसिंह परिपालय माञ्च भक्तम्। रात्रिञ्चरादिजठरात्परिसंश्रियमान रक्तं निपीय परिकल्पितसाश्रिमाला। विद्राविताखिलसुरोग्रनृसिंहरूपा श्रीनारसिंह परिपालय माञ्च भक्तम्। योगीन्द्रयोगपरिरक्षण देवदेव दीनार्तिहारि विभवागमगीयमान। मां वीक्ष्य दीनमशरण्यमगण्यशील श्रीनारसिंह परिपालय माञ्च भक्तम्। प्रह्लादश्लोकनिवारण भद्रसिंह नक्तं चरेन्द्रमदखण्डन वीरसिंह। इन्द्रादिदेवजनसन्नुतपादपद्मा श्रीनारसिंह परिपालय माञ्च भक्तम्। तापत्रयाब्धिपरिशोषणबाडवाग्ने ताराधिपपत्रिनिभावनदानवारी श्रीराजराजवरदाखिललोकनाथ श्रीनारसिंह परिपालय मां च भक्तम्। ज्ञानेन केचिदिवलम्ब्य पदाम्बुजन्ते केचित्सुकर्मनिकरेण परे च भक्त्या मुक्तिं गताः खलु जना कृपया मुरारे श्रीनारसिंह परिपालय मां च भक्तम्। नमस्ते नारसिंहाय नमस्ते मधुवैरिणे नमस्ते पद्मनेत्राय नमस्ते दुःखहारिणे नमस्ते दुःखहारिणे। ध्यायामि नरसिंहाख्य ब्रह्मवेदान्तगोचरं भवाब्धितरुणोपायं शङ्खचक्रं धरं पदम्। नीलां रमां च परिभूय कृपारसेन स्तम्भे स्वशक्तिमनघां विनधाय देवीं प्रह्लादरक्षणविदायवती कृपाते श्रीनारसिंह परिपालय मां च भक्तम्। इन्द्रादिदेवनिकरस्य किरीटकोटि प्रत्युक्तरत्नप्रतिबिम्बितपादपद्मा कल्पान्तकालघनगर्जनतुल्यनादा श्रीनारसिंह परिपालय मां च भक्तम्। प्रह्लादयीड्य प्रलयार्कसमानवक्त्रा हुङ्कारनिर्जितनिशाचरबृन्दनाथ श्रीनारदादिमुनिसङ्गसुधीयमाना श्रीनारसिंह परिपालय मां च भक्तम्। रात्रिञ्चरादिजठरात्परिसंश्रियमान रक्तं निपीय परिकल्पितसाश्रिमाला विद्राविताखिलसुरोग्रनृसिंहरूपा श्रीनारसिंह परिपालय मां च भक्तम्। योगीन्द्रयोगपरिरक्षणदेवदेव दीनार्तिहारि विभवागमगीयमाना मां वीक्ष्य दीनमशरण्यमगण्यशीला श्रीनारसिंह परिपालय मां च भक्तम्। प्रह्लादश्लोकनिवारणभद्रसिंह नक्तं चरेन्द्रमदखण्डनवीरसिंह इन्द्रादिदेवजनसन्नुतपादपद्मा श्रीनारसिंह परिपालय मां च भक्तम्। तापत्रयाब्धिपरिशोषणबाडभाग्ने ताराधिपपत्रिनिभावनदानवारे श्रीराजराजवरदाखिललोकनाथ श्रीनारसिंह परिपालय मां च भक्तम्। ज्ञानेन केचिदिवलम्ब्य पदाम्बुजन्ते केचित्सुकर्मनिकरेण परे च भक्त्या मुक्तिं गताः खलु जना कृपया मुरारे श्रीनारसिंह परिपालय मां च भक्तम्। नमस्ते नारसिंहाय नमस्ते मधुवैरिणे नमस्ते पद्मनेत्राय नमस्ते दुःखहारिणे नमस्ते दुःखहारिणे। ध्यायामि नरसिंहाख्य ब्रह्मवेदान्तगोचरं भवाब्धितरुणोपायं शङ्खचक्रं धरं पदम्। नीलां रमां च परिभूय कृपारसेन स्तम्भे स्वशक्तिमनघां विनधाय देवीं प्रह्लादरक्षणविदायवती कृपाते श्रीनारसिंह परिपालय मां च भक्तम्। इन्द्रादिदेवनिकरस्य किरीटकोटि प्रत्युक्तरत्नप्रतिबिम्बितपादपद्मा कल्पान्तकालघनगर्जनतुल्यनादा श्रीनारसिंह परिपालय मां च भक्तम्। प्रह्लादईड्य प्रलयार्कसमानवक्त्रा हुङ्कारनिर्जितनिशाचरबृन्दनाथ श्रीनारदादिमुनिसङ्गसुधीयमाना श्रीनारसिंह परिपालय मां च भक्तम्। रात्रिञ्चरादिजठरात्परिसंश्रियमाना रक्तं निपीय परिकल्पितसाश्रिमाला विद्राविताखिलसुरोग्रनृसिंहरूपा श्रीनारसिंह परिपालय मां च भक्तम्। योगीन्द्रयोगपरिरक्षणदेवदेव दीनार्तिहारि विभवागमगीयमाना मां वीक्ष्य दीनमशरण्यमगण्यशीला श्रीनारसिंह परिपालय मां च भक्तम्। प्रह्लादश्लोकनिवारणभद्रसिंह नक्तं चरेन्द्रमदखण्डनवीरसिंह इन्द्रादिदेवजनसन्नुतपादपद्मा श्रीनारसिंह परिपालय मां च भक्तम्। तापत्रयाब्धिपरिशोषणबाडवाग्ने ताराधिपपत्रिनिभावनदानवारे श्रीराजराजवरदाखिललोकनाथ श्रीनारसिंह परिपालय मां च भक्तम्। ज्ञानेन केचिदिवलम्ब्य पदाम्बुजन्ते केचित्सुकर्मनिकरेण परे च भक्त्या मुक्तिं गताः खलु जना कृपया मुरारे श्रीनारसिंह परिपालय मां च भक्तम्। नमस्ते नारसिंहाय नमस्ते मधुवैरिणे नमस्ते पद्मनेत्राय नमस्ते दुःखहारिणे नमस्ते दुःखहारिणे।